विश्वविद्विश्वजित्कर्ता विश्वात्मा विश्वतोमुखः विश्वेश्वरो विश्वयोर्नियातात्मा जितेन्द्रियः कालाश्रया कालकर्ता कालः कालनाशनः महायोगी महासिद्धि महात्मा सुमहाबलः प्रभुर्विभुर्भूतानाथो भूतात्मा भुवनेश्वरः भूतभव्यो भावितात्मा भूतान्तःकरणं शिवः शरण्या कमलानन्दो नन्दनो नन्दवर्धनः वरेण्यो वरदो योगी सुसंयुक्ता प्रकाशकः प्राप्तयाना परप्राणा भूतात्मा प्रियता प्रियः नया सहस्रपात् साधु दिव्यकुण्डलमण्डितः अव्याङ्गधारिधीरात्मा सविता वायुवाहनः समाहितामतीर्थाता विधाता कृतमङ्गलः कपर्दी कल्पपाद्रुद्रा सुमना धर्मवत्सलः समायुक्तो विमुक्तात्मा कृतात्मा कृतीनां वरः अविचिन्त्य वपुश्रेष्ठो महायोगी महेश्वरः कान्ताकामारिरादित्यो नियतात्मा निराकुलः कामकारुणिकाकर्ता कमलाकरबोधनः सप्तसप्तिरचिन्त्यात्मा महाकारुणिकोत्तमः सञ्जीवनो जीवनातो जियो जीवो जगत्पतिः अयुक्तो विश्वनिलय संविभागी वृषध्वजः वृषाकपि कल्पकर्ता कल्पान्तःकरणो रविः एकचक्रारथो मौनी सुरधो रतिनां वरः शुक्रधनो रश्मिमाली तेजो राशिर्वभावसुः दिव्यकृद्दीनकृद्देवो देवदेवो दिवस्पृतिः दीननाथो हरो होता दिव्यबाहुर्दिवाकरः यज्ञो यज्ञपतिर्पूषा स्वर्णरेता परावरः परापरग्नस्तरणी रंशुमाली मनोहरः प्राज्ञपतिः सूर्य सविता विष्णुरंशुमान् सदा गतिर्गन्धवहो विहितो विधिराशुगः पतङ्गापतगस्तानो विहङ्गो विहगो वरः हर्यश्वो हरिताश्वश्च हरिषध्वो जगत्प्रियः त्र्यम्बका सर्वधमनो भावितात्मा विषग्वरः अलोकाकृल्लोकनाथो लोकलोकानमस्कृतः कालकल्पान्तको वह्नि स्तपना सम्प्रतापनः विलोचनो विरूपाक्ष सहस्राक्ष पुरन्दरः सहस्रारश्मिर्मिहिरो विविधाम्बरभूषणः खगाप्रतर्दनो धन्यो हयगो वाग्विशारदः श्रीमान् शिशिरो वाग्मी श्रीपति श्रीनिकेतनः श्रीकण्ठ श्रीधरा श्रीमान् श्रीनिवासो वसुप्रदः कामचारी महामायो महग्रो विदितामयः तीर्थक्रियवान् सुनयो विभक्तो भक्तवत्सलः कीर्तिकरो नित्यो कुण्डलीकवचीरतिः हिरण्यरेतसप्तश्वा प्रयतात्मा परन्तपः बुद्धिमानामरश्रेष्ठो रोचिष्णुपाकशासनः समुद्रोधनदो दाता मदान्तकश्मलापः तमोघ्नोद्वान्तः वह्नि रोतान्तकरणो गुहा पशुमान् प्रयतानन्दो
भूतेशा श्रीमतां वरः नित्योदितो नित्यरता सुरेशा सुरपूजितः अजितो विजितो जेता जङ्गमास्तावरात्मकः जीवनन्दो नित्यगामी विजेता विजयप्रदः पर्जन्योऽग्निस्थितिस्तेयो स्थविरोधा निरञ्जनः प्रद्योतनो रथारूढो सर्वलोकप्रकाशकः ध्रुवो मेषी महावीर्यो हंससंसारतारका सृष्टिकर्ता क्रियाहेतुर्मार्ताण्डो मरुतां पतिः मारुत्वान्दहनस्त्वष्टा भगो भर्गोर्यमा कपिः वरुणेशो जगन्नाथा कृताकृत्या सुलोचनः विवास्वान् भानुमान् कार्या कारणस्तेजसां निधिः असङ्गामी तिग्मशुर्धा मां शुर्दीप्तादिदीतिथि सहस्रदीतिथिर्बन्ना सहस्रांशुर्दिवाकरः गवस्तिमान् दीतिदिमान् स्वग्रीमानिकुलद्युतिः भास्करासुरकार्यज्ञा सर्वज्ञास्तिकर्णधीतिथि सुरज्येष्ठा सुरपतिर्बहुज्ञो वचसां पतिः तेजो निधिर्बृहत्तेजा बृहत्कीर्ति बृहस्पतिः अहिमानूर्जितो धीमा नामुक्ता कीर्तिवर्धनः महावैद्यो गणपति धनेशो गणनायकः तीव्रप्रतापनास्तापि तापनो विश्वतापनः कर्तस्वरो हृषीकेश पद्मानन्दोऽतिनन्दितः पद्मनाभो मृताहारा स्थितिमान् केतुमान्नभः अनाद्यन्तोच्युतो विश्वो विश्वमित्रो गृणीर्विराट् आमुक्तकवचो वाग्मी कञ्चुकी विश्वभावनः अनिमित्ता गतिश्रेष्ठा शरण्या सर्वतोमुखः विगाही वेणुरसः समायुक्ता समाक्रतुः धर्मकेतुर्धर्मरतिः संहर्ता संमयो यमः प्रणतार्ति हरो वायु सिद्धकार्यो जनेश्वरः नभो विगाहना सत्या सवितात्मा मनोहरः हरिहरिर्रहो वायु ऋतुकालानलुद्युति सुखसेव्यो महातेज जगतामेककारणं महेन्द्रो विष्णुदास्तोत्रं स्तुतिहेतुप्रभाकरः सहस्राकर आयुष्मान् आरोषा सुखदा सुखिः व्याधिः सुखदा सौख्यं कल्याणकलतां वरः आरोग्यकारणं सिद्धि वृद्धिर्बृहस्पतिः हिरण्यरेत आरोग्यं विद्वान् भद्रो बुधो महान् प्राणवान् धृतिमान् घर्मा कर्मा रुचिप्रदः सर्वप्रिया सर्वसः सर्वशत्रुविनाशनः प्रांशुर्विद्योतनोद्योता सहस्राकिरणाकृतिः केयूरीभूषणोद्भासी भासितो भासनो नलः शरण्यार्थी हलो होता कद्योता खगसात्तमः सर्वद्योतो भवद्योतो सर्वद्युतिकरो मतः कल्याणकल्याणकरः कल्यकल्याकरा कविः कल्याणकृत्कल्यावपुः सर्वकल्याणभाजनम् शान्तिप्रिया प्रसन्नात्मा प्रशान्ता प्रशमा प्रियः उदारा कर्मसुनया सुवच्चा वच्चसोज्ज्वलः वच्चस्वी वच्चसामीशा स्त्रैलोकेशा वशानुगः तेजस्वी सुयशा वर्ष्मी वर्णाध्यक्षो बलिप्रियः यशस्वी तेजो निलया
तेजस्वी प्रकृतिस्थितः आकाशशीघ्रगतिराशु गतिमान् खगः गोपतिर्गाः देवेशो गोमनेका प्रभञ्जनः जनिता प्रजनो जीवो दीपः सर्वप्रकाशकः सर्वसाक्षी योगनित्यो नभस्वानसुरान्तकः रक्षोघ्नो विघ्नशमन किरीटी सुमनप्रियः मरीचिमालिसुमति कृताभिज्ञा विशेषकः शिष्टाचार शुभाचार स्वचाराचारतत्परः मन्दारामटरो वेणु क्षुधापाक्ष्मापतिर्गुरुः सुविशिष्णो विशिष्टात्मा विधेयो ज्ञानशोभनः महाश्वेता प्रियो ज्ञेया सामगो मोक्षदायकः सर्ववेदप्रगीतात्मा सर्ववेदालयो महान् वेदमूर्तिश्चतुर्वेदो वेदभृद्वेदपारगः क्रियावानासितो जिष्णु वरीयं शूर्वरप्रदः व्रतचारी व्रतरतो लोकबन्धुरलङ्कृतः अलङ्कारक्षरो वेद्यो विद्यावान् विदितायशः आकारो भूषणो भूष्यो भूष्णुर्भुवनपूजितः चक्रपाणिर्ध्वजाधरः सुरेशो लोकवत्सलः वाग्मीपतिर्महाबहु प्रकृतिर्विकृतिर्गुणः अन्धकारापः श्रेष्ठो युगावर्तो युगाधिकृत् अप्रमेय सदा योगी निरहङ्कार ईश्वरः शुभप्रदा शुभशास्ता शुभकर्मा शुभप्रदः सत्यवान् श्रुतिमानुच्चैर्नकारो वृद्धिदो नलः बलभृद्बलतो बन्धुर्मतिमान् बलिनां वरः अनङ्गो नागराजेन्द्र पद्मयो निर्गणेश्वरः संवत्सरा ऋतुर्नेता कालचक्राप्रवर्तकः पद्मेक्षण पद्मयोनि पद्मवानामरप्रभुः सुमूर्ति सुमतिः सोमो गोविन्दो जगदादिजः पीतवासा कृष्णवासा दिग्वासस्तीन्द्रियातिगः अतीन्द्रियो नेकरूपा स्कन्दा परपुरञ्जयः शक्तिमान् जलदृग्भास्वान् मोक्षहेतुरयोनिजः सर्वदर्शी जितादर्शो दुःस्वप्नाशुभनाशनः माङ्गल्यकर्ततरनिर्वेगवान् कश्मलापः स्पष्टाक्षरो महामन्त्रो विशाखायजनप्रियः विश्वकर्मा महाशक्तिर्युतिरिशो विहङ्गमः विचक्षणो दक्ष इन्द्र प्रत्यूषा प्रियदर्शनः अखिन्नो वेदनिलयो वेदविद्वादिताशयः प्रभाकरो जितरिपुसुजनो ऋणसारथिः कुनाशी सुरतस्कन्दो महितो भीमतो गुरुः ग्रहराजो ग्रहपतिर्गहनक्षत्रमण्डलः भास्करा सततानन्दो नन्दनो नरवाहनः मङ्गलोता मङ्गलावान् माङ्गल्यो मङ्गलावः माङ्गल्यचारुचरिता शीर्णसर्वव्रतो व्रतिः चतुर्मुखा पद्ममाली पूतात्मा प्रणतार्तिः अकिञ्चन सतामीशो निर्गुणो गुणवान् शुचिः सम्पूर्णा पुण्डरीकाक्षो विधेयो योगतत्परः सहस्रांशो क्रतुमती सर्वज्ञ सुमती सुवाक् सुवाहनो माल्यदामा कृतहारो हरिप्रियः ब्रह्मप्रचेत प्रतिता प्रयतात्मा स्थिरात्मकः शतबिन्दुशतमुखो गरियाननलाप्रभः धीरो महत्तरो विप्र पुराणपुरुषोत्तमः विद्यराजाधिराजो हि विद्यावान् भूतिदस्थितः
अनिर्देश्य वपुः श्रीमान् विपाप्मा बहुमङ्गलः स्वस्थितासुरधा स्वर्णो मोक्षदो बलिकेतनः निद्व्यन्दो द्वन्द्वः स्वर्गः सर्वगः सम्प्रकाशकः दयालु सूक्ष्मदीक्षान्ति क्षेमक्षेमास्थितिप्रियः भूधरो भूपतिर्वक्ता पवित्रात्मा त्रिलोचनः महावराह प्रियक्रुद्धाथा भोक्ता भयप्रदः चक्रवर्ती धृतिकरः सम्पूर्णोत्तमहेश्वरः चतुर्वेदाधरो चिन्त्यो विनिन्द्यो विविधाशनः विचित्रारत एकाकी सप्तसप्तिपरात्परः सर्वोदातिस्थितिकरः स्थितिस्तेया स्थितिप्रियः निष्कला पुष्कलो विभुर्वासुमान् वासवप्रियः पशुमान् वासवः स्वामी वसुधामा वसुप्रदः बलवान् ज्ञानसंस्त्वत्वा मोङ्कारस्त्रिषु संस्थितः सङ्कल्पयो निर्धनकृद्भा भगवान् कारणप्पवः नीलकण्ठो धनाध्यक्षचतुर्वेदप्रियं वदः वषट्कारो दातहोता स्वाहाकारो हुताहुतिः जनार्दनो जनानन्दो नरो नारायणोऽम्बुधः सन्देहनाशनो वायुर्ध्वनिसुरनमस्कृतः विग्रही विमलो विन्दुर्विशोको विमलद्युतिः द्युतिमान् द्योतनो विद्युद्विद्यावान् विदितो बलिः गर्मदो हिमदो हासा कृष्णवर्त्मा सुताजितः सावित्रीभावितो राजा विश्वामित्रो गृणीर्विराट् सप्तार्ची सप्ततुरगा सप्तलोकानमस्कृतः सम्पूर्णो रथजगन्नाथा समानशोभनप्रियः सर्वात्मा सर्वकृत्सृष्टिः सप्तिमान् सप्तमीप्रियः सुमेधा मेदिको मेद्यो मेधावी मधुसूदनः अङ्गिरापतिकालग्नो धूमकेतुसुकेतनः सुखी सुखप्रदा सौख्या कान्तिप्रियो मुनिः सन्तापना सन्तपना आतपस्तापसाम्पतिः उमापति सहस्रांशु प्रियकारी प्रियङ्करः प्रीतिर्विमन्युरम्भोस्ताखञ्जनो जगतां पतिः जगत्पिता प्रीतमाना स्वर्गखर्गो गुहोचलः सर्वगो जगदानन्दो जगन्नेता सुरारिः श्रेयस्करो ज्यायान् महान् उत्तम उद्भवः उत्तमो मेरुमेयोधाधरनो धरणीधरः धराध्यक्षो धर्मराजो धर्मा प्रवर्तकः रथाध्यक्षो रथगतिस्तरुणस्तनितो नलः उत्तरोन्नुत्तरस्तापि अवाक्पातिरपाम्पतिः पुण्यसङ्कीर्तनः पुण्यो हेतुर्लोकात्रयाश्रयः स्वर्भानुर्विगतानन्दो विशिष्टोत्कृष्टकर्मकृत् व्याधिप्रणाशनक्षेमा शूरसर्वाजितांवरः एकरथो रथाधीशा पीतशरस्य हि वैवस्वता गुरुर्मृत्युर्धर्मनित्यो महाव्रतः प्रलम्बाहरसञ्चारी प्रद्योतितानलः सन्तापहृत्परो मन्त्रमूर्तिर्महाबलः श्रेष्ठात्मा सुप्रियः शम्भुर्मरुतामीश्वरेश्वरः संसारागतिविच्छेत्ता संसारार्णवतारकः सप्तजिह्वा सहस्राक्षी रत्नगर्भोपराजितः धर्मकेतुरमेयात्मा धर्मावरप्रदः लोकसाक्षी लोकगुरुर्लोकेशच्छण्डवाहनः धर्मायुपोयुपवृक्षो धनुष्पाणिर्तनुर्धनः पीनकदृक्महोत्साहो महामायो महाशनः
वीरशक्तिमातां श्रेष्ठा सर्वशस्त्राभृतां वरः ज्ञानगम्यो दुराराध्यो लोहिताङ्गो विवर्धनः खगोन्दो धर्मदो नित्यो धर्मकृच्छित्रविक्रमः भगवानात्मवान् मन्त्रस्तक्षरो नीललोहितः एकोनेकस्तैकाला सविता समितिञ्जयः शार्ङ्गधन्वानलो भीमा सर्वा प्रवरणायुधः सुकर्मा परमेष्टि च नकापाली दिवि स्थितः वदान्यो वासुकिर्वैद्वा आत्रेयो दापराक्रमः द्वापरा परमोदारा परमो ब्रह्मचर्यवान् उदीच्यावेशो मुकुटि पद्महस्तो हिमांशुभृत् सीतः प्रसन्नवदना पद्मोदरनिबाननः सायं दिवा दिव्यवपुरा निद्येशो महालयः महारथो महानीशा शेषसत्त्वारजस्तमः धृततापात्रपत्रीमो विमर्शी निर्णयस्थितः अहिंसका शुद्धमतिरद्वितीयो विवर्धनः सर्वदोदनदो मोक्षो विहारी बहुदायकः चारुरात्रिहरो नाथो भगवान् सर्वगोव्ययः मनोहरा वपुःशुभ्रा शोभना सुप्रभावनः सुप्रभावा सुप्रतापा सुनेत्रो दिग्विदिक्पतिः राज्ञिप्रिया शब्दकरो ग्रहेशस्तिमिरापः संहिकेया रिपुर्देवो वरदो वरनायकः चतुर्भुजो महायोगी योगीश्वरापतिस्तथा अनादिरूपोदितिजो रत्नकान्तिप्रभामयः जगत्प्रदीपविस्तीर्णो महाविस्तीर्णमण्डलः एकचक्रारथस्वर्गरथस्वर्णा शरीरदृक् निरालम्बो गगनगो धर्मकर्मा प्रभावकृत् धर्मात्मा कर्मणां साक्षी प्रत्यक्षा परमेश्वरः मेरुसेवी सुमेधावी मेरुरक्षाकरो महान् आधारभूतो रतिमां तथा च धनाद्यन्यकृत् पापसन्तापहर्ता च मनोवाञ्छितदायकः रोगहर्ता राजदायी रमणीयगुणोन्नृणिः कालत्रायानन्तरूपो मुनिवृन्दा नमस्कृतः सन्ध्यारागाकरसिद्धा सन्ध्यावन्दनवन्दितः साम्राज्यदाननिरता सामराधानतोषवान् भक्तदुःखक्षयकरो भवसागरतारकः भयापहर्ता भगवानप्रमेया पराक्रमः मनुस्वामी मनुपतिर्मन्यो मन्वन्तराधिपः इति श्रीसूर्यसहस्रनामस्तोत्रं सम्पूर्णम्।